श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततुमुक्ताय भक्तास्तां पर्युपासते एताप्यक्षरमव्यक्तं श्रीभगवा सक्त चेतसाम् अव्यक्ता दुःखं देहवद्भिरवाप्यते हेतु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्येनैव योगेन मांशमुपासते तेषामहं समुद्धता मृत्युसंसार निवसिष्ठसि मयि एव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्लोशि मि स्थिरम् अभ्यासयोगेन ततो मामिच्छार्थं धनञ्जय अभ्यासेप्य समर्थोऽसि भव मदर्थमपि कर्माणि पूर्वं सिद्धिमवाप्सि